ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां षड्विंशः पाठः। षड्विंशः अकारान्तः पुल्लिङ्गः, षड्विंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। षड्विंशः विशेषणं, पाठः विशेष्यः। षट्च विंशतिश्च षड्विंशतिः, षड्विंशतेः पूरणः षड्विंशः। 26वां पाठ पितापुत्रयोः संवादः। पितापुत्रयोः अकारान्तः पुल्लिङ्गः, पितापुत्रशब्दः षष्ठी विभक्तिः द्विवचनं। संवादः अकारान्तः पुल्लिङ्गः, संवादशब्दः प्रथमा विभक्तिः एकवचनं। पिता च पुत्रश्च पितापुत्रौ तयोः पितापुत्रयोः। सम्यग्वादः संवादः। पितापुत्र का संवाद। पिता अयि जात गोविंद अपि समाप्तं संध्यावन्दनम्। अयि अव्ययः, जात अकारान्तः पुल्लिङ्गः, जातशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। गोविंद अकारान्तः पुल्लिङ्गः, गोविन्दशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। अपि अव्ययः, समाप्तम् अकारान्तः नपुंसकलिङ्गः, समाप्तशब्दः प्रथमा विभक्तिः एकवचनं। संध्यावन्दनम् अकारान्तः नपुंसकलिङ्गः, संध्यावन्दनशब्दः प्रथमा विभक्तिः एकवचनं। जात विशेषणं, गोविन्द विशेष्यः। समाप्तं विशेषणं, संध्यावन्दनं विशेष्यः। संध्यायाः वन्दनं, संध्यावन्दनं। हे पुत्र गोविंद, क्या संध्यावंदन समाप्त हुआ? पुत्रः समाप्तं खलु। समाप्तम् अकारान्तः नपुंसकलिङ्ग, समाप्तशब्दः प्रथमा विभक्तिः एकवचनं। खलु अव्ययः। समाप्त हुआ। वस्त्राणि परिदधामि, वस्त्राणि अकारान्तः नपुंसकलिङ्ग, वस्त्रशब्दः द्वितीया विभक्तिः बहुवचनं। परिदधामि परिपूर्वक दुधाय धारणपोषणयोः धातुः लट्लकार उत्तमपुरुषः एकवचनं। वस्यते आच्छाद्यते अनेन इति वस्त्रम्। तानि वस्त्राणि वस्त्रों को धारण कर रहा हूँ। सन्नद्ध अहम तातचरणानाम् आज्ञा पालने। सन्नद्ध अकारान्तः पुल्लिङ्गः, सन्नद्ध शब्दः प्रथमा विभक्तिः एकवचनम्। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। तातचरणानाम् अकारान्तः पुल्लिङ्गः, तातचरणशब्दः षष्ठी विभक्तिः बहुवचनम्। आज्ञापालने अकारान्तः नपुंसकलिङ्ग, आज्ञापालनशब्दः सप्तमी विभक्तिः एकवचनं। तातस्य चरणाः, तातचरणाः तेषां तातचरणानाम्। आज्ञायाः पालनम्, आज्ञापालनं तस्मिन् आज्ञापालने। मैं पिताजी के आज्ञा पालन में तैयार हूँ। पिता अद्य तावत् अनध्यायः वर्तते। अद्य अव्ययः, तावत् अव्ययः, अनध्यायः अकारान्तः पुल्लिङ्गः, अनध्यायशब्दः प्रथमा विभक्तिः एकवचनं। वर्तते वृत्तुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। न अध्यायः, अनध्यायः। आज अनध्याय है। आगच्छ मया सह उद्यानम्। आगच्छ। गम्लरि गतौ धातुः लोट् लकार मध्यमपुरुषः एकवचनं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। सः अव्ययः। उद्यानम् अकारान्तः नपुंसकलिङ्ग, उद्यानशब्दः द्वितीया विभक्तिः एकवचनं। मेरे साथ उद्यान को आओ। तत्र हि कञ्चित् कालं विहरावः। तत्र अव्ययः, हि अव्ययः, कञ्चित् अव्ययः, कालम् अकारान्तः पुल्लिङ्गः, कालशब्दः द्वितीया विभक्तिः एकवचनं। विहरावः विपूर्वक ह्री हरणे धातुः लट्लकार उत्तमपुरुषः द्विवचनं। वहाँ थोड़ा समय घूमते हैं। पुत्रः यत् भवद्भ्यः रोचते तदेव मम प्रियम्। यत् सर्वनाम नपुंसकलिङ्ग, यत् शब्दः प्रथमा विभक्तिः एकवचनं। भवद्भ्यः सर्वनाम पुल्लिङ्ग, भवतु शब्दः
चतुर्थी विभक्ति बहुवचनं रोचते रुचदीप्तावभिप्रीतौ च धातुः लट् लकार प्रथमपुरुषः एकवचनं तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं प्रियम् अकारान्तः नपुंसकलिंग प्रिय शब्दः प्रथमा विभक्तिः एकवचनम्। जो आपको अच्छा लगता है वही मुझे प्रिय है। एतत् भवतां पादुकायुगम् एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं भवतां सर्वनाम पुल्लिंग भवतु शब्दः षष्ठी विभक्तिः बहुवचनं पादुकायुगम् अकारान्तः नपुंसकलिंग पादुकायुग शब्दः प्रथमा विभक्तिः एकवचनं। पादुकयोः युगं पादुकायुगम् एतद् विशेषणं पादुकायुगं विशेष्यः। ये आपके जूते। एषा च वेत्रयष्टिः एषा सर्वनाम स्त्रीलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः वेत्रयष्टिः इकारान्तः स्त्रीलिंगः वेत्रयष्टि शब्दः प्रथमा विभक्तिः एकवचनम्। एषा विशेषणं वेत्रयष्टिः विशेष्यः। ये आपकी छड़ी। पिता अयि वत्स ननु पश्य एताम् उद्यानशोभाम् अयि अव्ययः वत्स अकारान्तः पुल्लिंगः वत्स शब्दः संबोधन प्रथमा विभक्तिः एकवचनं ननु अव्ययः पश्य दृशिर् प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं एताम् सर्वनाम स्त्रीलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं उद्यानशोभाम् आकारान्तः स्त्रीलिंगः उद्यानशोभा शब्दः द्वितीया विभक्तिः एकवचनम्। एतां विशेषणम् उद्यानशोभां विशेष्यः। उद्यानस्य शोभा उद्यानशोभा ताम उद्यानशोभां। हे वत्स इस उद्यान की शोभा को देखो। पुत्रः। दृष्टा किल एषा दृष्टा आकारान्तः स्त्रीलिंगः दृष्टा शब्दः प्रथमा विभक्तिः एकवचनं किल अव्ययः एषा सर्वनाम स्त्रीलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। यह देखा गया। मनोहरं खलु एतद् उद्यानम् अद्य प्रभाते। मनोहरम् अकारान्तः नपुंसकलिंग मनोहर शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् उद्यानम् अकारान्तः नपुंसकलिंग उद्यान शब्दः प्रथमा विभक्तिः एकवचनम् अद्य अव्ययः प्रभाते अकारान्तः पुल्लिंगः प्रभात शब्दः सप्तमे विभक्तिः एकवचनम्। मनोहरम् एतत् विशेषणे उद्यानं विशेष्यः। आज प्रातःकाल यह उद्यान मनोहर है। पुष्पाणाम् अतीव मधुरः गन्धः जनानां चित्तं तोषयति। पुष्पाणाम् अकारान्तः नपुंसकलिंग पुष्प शब्दः षष्ठी विभक्तिः बहुवचनम् अतीव अव्ययः मधुरः अकारान्तः पुल्लिंगः मधुर शब्दः प्रथमा विभक्तिः एकवचनं गन्धः अकारान्तः पुल्लिंगः गन्ध शब्दः प्रथमा विभक्तिः एकवचनं जनानाम् अकारान्तः पुल्लिंगः जन शब्दः षष्ठी विभक्तिः बहुवचनं चित्तम् अकारान्तः नपुंसकलिंग चित्त शब्दः द्वितीया विभक्तिः एकवचनम् अकारान्तः नपुंसकलिंग चित्त शब्दः द्वितीया विभक्तिः एकवचनं तोषयति तुष प्रीतौ धातुः निजन्त लट् लकार प्रथम पुरुषः एकवचनं। मधुरः विशेषणं गन्धः विशेष्यः। फूलों का बहुत ही मधुर गंध लोगों के चित्त को प्रसन्न करता है। शीतः वायुः मंदं मंदं वहति नाशयति च तेषाम् आलस्यम्। शीतलः अकारान्तः पुल्लिंगः शीतल शब्दः प्रथमा विभक्तिः एकवचनं वायुः उकारान्तः पुल्लिंगः वायु शब्दः प्रथमा विभक्तिः एकवचनं मंदम् अव्ययः वहति वह प्रापणे धातुः लट् लकार प्रथम पुरुषः एकवचनं नाशयति णश अदर्शने धातुः
निजंत लट् लकार प्रथम पुरुषः एकवचनं च अव्ययः तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनम् आलस्यम् अकारान्तः नपुंसकलिंग आलस्य शब्दः द्वितीया विभक्तिः एकवचनम् शीतलः विशेषणं वायुः विशेष्यः मंदम मंदम क्रिया विशेषणम शीतल वायु धीरे धीरे बहता है और उनके आलस्य को नष्ट करता है। बालसूर्यस्य किरणाः प्रकाशन्ते नाशयन्ति च निशायाः अंधकारम् बालसूर्यस्य अकारान्तः पुल्लिंगः बालसूर्य शब्दः षष्ठी विभक्तिः एकवचनं किरणाः अकारान्तः पुल्लिंगः किरण शब्दः प्रथमा विभक्तिः बहुवचनं प्रकाशन्ते प्रपूर्वक काश्रीदीप्तौ धातुः लट् लकार प्रथम पुरुषः बहुवचनं नाशयन्ति णश अदर्शने धातुः लट् लकार प्रथम पुरुषः बहुवचनं च अव्ययः निशायाः आकारान्तः स्त्रीलिंगः निशा शब्दः षष्ठी विभक्तिः एकवचनम् अंधकारम् अकारान्तः पुल्लिंगः अंधकार शब्दः द्वितीया विभक्तिः एकवचनम् बालः सूर्यः बालसूर्यः तस्य बालसूर्यस्य बालसूर्य के किरण प्रकाशित होते हैं और रात्रि के अंधकार को नष्ट करते हैं। पिता साधु उक्तम कुशलेन कुमारेण साधु अव्ययः उक्तम अकारान्तः नपुंसकलिंग उक्त शब्दः प्रथमा विभक्तिः एकवचनं कुशलेन अकारान्तः पुल्लिंगः कुशल शब्दः तृतीया विभक्तिः एकवचनं कुमारेण अकारान्तः पुल्लिंगः कुमार शब्दः तृतीया विभक्तिः एकवचनं कुशलेन विशेषणं कुमारेण विशेष्यः कुशल कुमार के द्वारा ठीक कहा गया। प्रभाते अभिनवम खलु दृश्यते सकलम विश्वम प्रभाते अकारान्तः पुल्लिंगः प्रभात शब्दः सप्तमी विभक्तिः एकवचनम् अभिनवम अकारान्तः नपुंसकलिंग अभिनव शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः दृश्यते दृशिर् प्रेक्षणे धातुः लट् लकार प्रथम पुरुषः एकवचनं सकलम अकारान्तः नपुंसकलिंग सकल शब्दः प्रथमा विभक्तिः एकवचनं विश्वम अकारान्तः नपुंसकलिंग विश्व शब्दः प्रथमा विभक्तिः एकवचनम् अभिनवम सकलम विशेषणे विश्वम विशेष्यः प्रातःकाल सारा विश्व नया दिखता है। पुत्रः अयि तात अस्मिन् वृक्षे एते वानराः विटपाद् विटपं प्लवन्ते अयि अव्ययः तात अकारान्तः पुल्लिंगः तात शब्दः संबोधन प्रथमा विभक्तिः एकवचनम् अस्मिन् सर्वनाम पुल्लिंग इदं शब्दः सप्तमी विभक्तिः एकवचनं वृक्षे अकारान्तः पुल्लिंगः वृक्ष शब्दः सप्तमी विभक्तिः एकवचनम् एते सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं वानराः अकारान्तः पुल्लिंगः वानर शब्दः प्रथमा विभक्तिः बहुवचनं विटपात् अकारान्तः पुल्लिंगः विटप शब्दः पंचमी विभक्तिः एकवचनं विटपम अकारान्तः पुल्लिंगः विटप शब्दः द्वितीया विभक्तिः एकवचनं प्लवन्ते प्लुङ्गतौ धातुः लट् लकार प्रथम पुरुषः बहुवचनम् अस्मिन् विशेषणं वृक्षे विशेष्यः एते विशेषणं वानराः विशेष्यः। पिताजी इस वृक्ष पर ये बंदर शाखा से शाखा को कूद रहे हैं। कुर्वन्ति च चीत्कारम उच्चैः कुर्वन्ति डुक्रिय करणे धातुः लट् लकार प्रथम पुरुषः बहुवचनं च अव्ययः चीत्कारम अकारान्तः पुल्लिंगः चीत्कार शब्दः द्वितीया विभक्तिः एकवचनम् उच्चैः अव्ययः और ऊंचा चीत्कार करते हैं। कुत्र नु वर्तते तेषां गृहं कुत्र अव्ययः नु अव्ययः वर्तते वृतुवर्तने धातुः लट् लकार प्रथम पुरुषः एकवचनं तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः प्रथमा विभक्तिः एकवचनम्। उनका घर कहाँ है? पिता न कुत्रापि तेषां गृहं न अव्ययः कुत्र अव्ययः अपि अव्ययः तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः प्रथमा विभक्तिः एकवचनम्। उनका घर कहीं नहीं। ते गृहं न कदापि रचयन्ति
ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं गृहम् अकारान्तः नपुंसकलिंग गृहशब्दः द्वितीया विभक्तिः एकवचनं न अव्ययः कदा अव्ययः अपि अव्ययः रचयन्ति रच प्रत्ययत्ने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। वे घर कभी नहीं बनाते हैं। वृक्षस्य शाखास्वेव वसन्ति वृक्षस्य अकारान्तः पुल्लिङ्गः वृक्षशब्दः षष्ठी विभक्तिः एकवचनं शाखासु आकारान्तः स्त्रीलिङ्गः शाखाशब्दः सप्तमी विभक्तिः बहुवचनं एव अव्ययः वसन्ति वसनिवासे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। वृक्ष के शाखाओं पर ही रहते हैं। रात्रावपि तत्रैव स्वपन्ति रात्रौ इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः सप्तमी विभक्तिः एकवचनम् अपि अव्ययः तत्र अव्ययः एव अव्ययः स्वपन्ति ईश्वपशये धातुः लट् लकार प्रथमपुरुषः बहुवचनं। रात्रि में भी वहीं सोते हैं। पुत्रः किं नु खलु तस्माद् विटपाद् उद्गच्छति किं सर्वनाम नपुंसकलिंग किं शब्दः प्रथमा विभक्तिः एकवचनं नु अव्ययः खलु अव्ययः तस्मात् सर्वनाम पुल्लिंग तत्शब्दः पंचमी विभक्तिः एकवचनं विटपात् अकारान्तः पुल्लिंगः विटपशब्दः पंचमी विभक्तिः एकवचनं उद्गच्छति उत्पूर्वक गम्लृ गतौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। तस्मात् विशेषणं विटपात् विशेष्यः। उस शाखा से क्या निकलता है? पिता भ्रमराः एव तत्र उड्डयन्ते भ्रमराः अकारान्तः पुल्लिङ्गः भ्रमरशब्दः प्रथमा विभक्तिः बहुवचनं एव अव्ययः तत्र अव्ययः उड्डयन्ते उत्पूर्वक डींग विहाय सागतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं। वहाँ भोरे ही उड़ रहे हैं। वानरैः चालितः सः विटपः वानरैः अकारान्तः पुल्लिङ्गः वानरशब्दः तृतीया विभक्तिः बहुवचनं चालितः अकारान्तः पुल्लिङ्गः चालितशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं विटपः अकारान्तः पुल्लिङ्गः विटपशब्दः प्रथमा विभक्तिः एकवचनं। चालितः सः विशेषणे विटपः विशेष्यः। बंदरों के द्वारा वह शाखा हिलाई गई है। तस्मात् ते गृहेभ्यः उड्डयन्ते तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं गृहेभ्यः अकारान्तः नपुंसकलिंग गृहशब्दः पंचमी विभक्तिः बहुवचनं उड्डयन्ते उत्पूर्वक डींग विहाय सागतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं। उससे वे घरों से उड़ रहे हैं। पुत्रः यथार्थम अवगतम तातेन यथार्थम अव्ययः अवगतम अकारान्तः नपुंसकलिंग अवगत शब्दः प्रथमा विभक्तिः एकवचनं तातेन अकारान्तः पुल्लिंगः तात शब्दः तृतीया विभक्तिः एकवचनं। पिताजी के द्वारा ठीक जाना गया। अत्रैव एतेषां मधुकोशः वर्तते अत्र अव्ययः एव अव्ययः एतेषां सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः बहुवचनं मधुकोशः अकारान्तः पुल्लिंगः मधुकोश शब्दः प्रथमा विभक्तिः एकवचनं वर्तते वृतु वर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। मधुनः कोशः मधुकोशः यही इनका छत्ता है। मालाकारेण अस्मान् मधुकोशात् मधुगृहीतं मालाकारेण अकारान्तः पुल्लिंगः मालाकार शब्दः तृतीया विभक्तिः एकवचनं अस्मात् सर्वनाम पुल्लिंग इदं शब्दः पंचमी विभक्तिः एकवचनं मधुकोशात् अकारान्तः पुल्लिंगः मधुकोश शब्दः पंचमी विभक्तिः एकवचनं मधु उकारान्तः नपुंसकलिंग मधु शब्दः द्वितीया विभक्तिः एकवचनं गृहीतम् अकारान्तः नपुंसकलिंग गृहीत शब्दः प्रथमा विभक्तिः एकवचनं। अस्मात् विशेषणं मधुकोशात् विशेष्यः। माली के द्वारा इस छत्ते से
मधु लिया गया। तद बहु मधुरम, तत् सर्वनाम नपुंसकलिंग, तत् शब्दः प्रथमा विभक्तिः एकवचनं, बहु अव्ययः मधुरम, अकारान्तः नपुंसकलिंग मधुर शब्दः प्रथमा विभक्तिः एकवचनं, वह बहुत मधुर है। पिता अयि जात उपयुक्ताः खलु भ्रमराः जनानाम्, अयि अव्ययः, जात अकारान्तः पुल्लिङ्गः जातशब्दः संबोधन प्रथमा विभक्तिः एकवचनम्, उपयुक्ताः अकारान्तः पुल्लिङ्गः उपयुक्तशब्दः प्रथमा विभक्तिः बहुवचनं, खलु अव्ययः, भ्रमराः अकारान्तः पुल्लिङ्गः भ्रमरशब्दः प्रथमा विभक्तिः बहुवचनं, जनानाम् अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः बहुवचनं। हे पुत्र, भ्रमर लोगों के लिए उपयुक्त हैं। पुष्पात् पुष्पं ते भ्रमन्ति चिन्वन्ति च लवशः मधु, पुष्पात् अकारान्तः नपुंसकलिंग पुष्पशब्दः पंचमी विभक्तिः एकवचनं, पुष्पम अकारान्तः नपुंसकलिंग पुष्पशब्दः द्वितीया विभक्तिः एकवचनं, ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, भ्रमन्ति भ्रमु अनवस्थाने धातुः लट्लकार प्रथमपुरुषः बहुवचनं, चिन्वन्ति ची चयने धातुः लट्लकार प्रथमपुरुषः बहुवचनं, च अव्ययः, लवशः अव्ययः, मधु उकारान्तः नपुंसकलिंग मधुशब्दः द्वितीया विभक्तिः एकवचनं। वे फूल से फूल को घूमते हैं और थोड़ा थोड़ा मधु इकट्ठा करते हैं। पुत्रः ननु कैः पदार्थैः निर्मितः अयं कोशः, ननु अव्ययः, कैः सर्वनाम पुल्लिंग किं शब्दः तृतीया विभक्तिः बहुवचनं, पदार्थैः अकारान्तः पुल्लिंगः पदार्थशब्दः तृतीया विभक्तिः बहुवचनं, निर्मितः अकारान्तः पुल्लिंगः निर्मितशब्दः प्रथमा विभक्तिः एकवचनं, अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं, कोशः अकारान्तः पुल्लिंगः कोशशब्दः प्रथमा विभक्तिः एकवचनं। कैः विशेषणं पदार्थैः विशेष्यः, निर्मितः अयं विशेषणे कोशः विशेष्यः। यह छत्ता किन पदार्थों के द्वारा बनाया गया? पिता सिक्थेन, सिक्थेन अकारान्तः नपुंसकलिंग सिक्थ शब्दः तृतीया विभक्तिः एकवचनं, सिंचति क्षरति इति सिक्थम, तेन सिक्थेन, मोम के द्वारा, एतत् सिक्थम बहु उपयुक्तम, एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं, सिक्थम अकारान्तः नपुंसकलिंग सिक्थ शब्दः प्रथमा विभक्तिः एकवचनं, बहु अव्ययः उपयुक्तम अकारान्तः नपुंसकलिंग उपयुक्त शब्दः प्रथमा विभक्तिः एकवचनं, एतद् विशेषणं उपयुक्तं विशेषणं, सिक्थम विशेष्यः। यह मोम बहुत उपयोगी है। सततम उद्यमशीलाः भ्रमराः, सततम अकारान्तः नपुंसकलिंग सतत शब्दः प्रथमा विभक्तिः एकवचनं, उद्यमशीलाः अकारान्तः पुल्लिंगः उद्यमशील शब्दः प्रथमा विभक्तिः बहुवचनं, भ्रमराः अकारान्तः पुल्लिंगः भ्रमर शब्दः प्रथमा विभक्तिः बहुवचनं। उद्यमशीलाः विशेषणं, भ्रमराः विशेष्यः। उद्यमं शीलं यस्य सः उद्यमशीलः, ते उद्यमशीलाः। भौरें हमेशा उद्यमशील हैं। यथा ते मधुनः संचयं लवशः कुर्वन्ति तथा छात्रैः ज्ञानस्य संचयः कर्तव्यः। यथा अव्ययः, ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, मधुनः उकारान्तः नपुंसकलिंग मधुशब्दः षष्ठी विभक्तिः एकवचनं, संचयं अकारान्तः नपुंसकलिंग संचय शब्दः द्वितीया विभक्तिः एकवचनं, लवशः अव्ययः, कुर्वन्ति डुक्रियकरणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं, तथा अव्ययः, छात्रैः अकारान्तः पुल्लिंगः छात्रशब्दः तृतीया विभक्तिः बहुवचनं, ज्ञानस्य अकारान्तः नपुंसकलिंग ज्ञानशब्दः षष्ठी विभक्तिः एकवचनं, संचयः अकारान्तः पुल्लिंगः संचय शब्दः प्रथमा विभक्तिः एकवचनं, कर्तव्यः अकारान्तः पुल्लिंगः कर्तव्य शब्दः प्रथमा विभक्तिः एकवचनं।
जैसे वे मधु का थोड़ा थोड़ा मधु को थोड़ा थोड़ा इकट्ठा करते हैं, वैसे छात्रों के द्वारा ज्ञान का संचय किया जाना चाहिए। ऋषीणां छात्रैः एवमेव पुरा ज्ञानस्य संचयः कृतः। ऋषीणाम् इकारान्तः पुल्लिङ्गः ऋषिशब्दः षष्ठी विभक्तिः बहुवचनं, छात्रैः अकारान्तः पुल्लिङ्गः छात्रशब्दः तृतीया विभक्तिः बहुवचनम्, एवम् अव्ययः एव अव्ययः पुरा अव्ययः ज्ञानस्य अकारान्तः नपुंसकलिङ्ग ज्ञानशब्दः षष्ठी विभक्तिः एकवचनं, संचयः अकारान्तः पुल्लिङ्गः संचयशब्दः प्रथमा विभक्तिः एकवचनं, कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनम। प्राचीन काल में ऋषियों के छात्रों के द्वारा ऐसे ही ज्ञान का संचय किया गया। पुत्रः अनुगृहीतः अस्मि एतेन तातवचनेन। अनुगृहीतः अकारान्तः पुल्लिङ्गः अनुगृहीत शब्दः प्रथमा विभक्तिः एकवचनम्, अस्मि असभुवि धातुः लट् लकार उत्तम पुरुषः एकवचनम्, एतेन सर्वनाम नपुंसकलिङ्ग एतत् शब्दः तृतीया विभक्तिः एकवचनं, तातवचनेन अकारान्तः नपुंसकलिङ्ग तातवचन शब्दः तृतीया विभक्तिः एकवचनम्। एतेन विशेषणं तातवचनेन विशेष्यः। तातस्य वचनं तातवचनं तेन तातवचनेन। मैं इस पिताजी के वचन से अनुग्रहित हूं। भ्रमरवत् पिपीलिका अपि भ्रमरवत् पिपीलिकापि उद्यमशीला इति अहं मन्ये। भ्रमरवत् अव्ययः, पिपीलिका आकारान्तः स्त्रीलिङ्गः पिपीलिका शब्दः प्रथमा विभक्तिः एकवचनम्, अपि अव्ययः उद्यमशीला आकारान्तः स्त्रीलिङ्गः उद्यमशीला शब्दः प्रथमा विभक्तिः एकवचनम्, इति अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं, मन्ये मनज्ञाने धातुः लट् लकार उत्तम पुरुषः एकवचनम्। भ्रमर के समान चींटी भी उद्यमशील है, ऐसा मैं मानता हूं। पिता बाढ़म, बाढ़म अव्ययः बहुत अच्छा। एते क्षुद्राः प्राणिनः स्वकर्मभिः सम्यक् उपदिशन्ति जनान्। एते सर्वनाम पुल्लिङ्ग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं, क्षुद्राः अकारान्तः पुल्लिङ्गः क्षुद्रशब्दः प्रथमा विभक्तिः बहुवचनं, प्राणिनः नकारान्तः पुल्लिङ्गः प्राणिन् शब्दः प्रथमा विभक्तिः बहुवचनं, स्वकर्मभिः नकारान्तः नपुंसकलिङ्गः स्वकर्मन् शब्दः तृतीया विभक्तिः बहुवचनं, सम्यक् अव्ययः उपदिशन्ति उपपूर्वक दिश अतिसर्जने धातुः लट् लकार प्रथम पुरुषः बहुवचनं, जनान् अकारान्तः पुल्लिङ्गः जनशब्दः द्वितीया विभक्तिः बहुवचनम्। एते क्षुद्राः विशेषणे प्राणिनः विशेष्यः। स्वस्य कर्म स्वकर्म तैः स्वकर्मभिः। ये क्षुद्र प्राणी अपने कर्मों के द्वारा लोगों को ठीक उपदेश करते हैं। पुत्रः अतः एव अस्माकं गुरवः कथयन्ति। अतः अव्ययः एव अव्ययः अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं, गुरवः उकारान्तः पुल्लिङ्गः गुरुशब्दः प्रथमा विभक्तिः बहुवचनं, कथयन्ति कथवाक्य प्रबंधे धातुः लट् लकार प्रथम पुरुषः बहुवचनं। इसलिए हमारे गुरु कहते हैं। ननु सृष्टेः निरीक्षणं कुरुत। ननु अव्ययः सृष्टेः इकारान्तः स्त्रीलिङ्गः सृष्टिशब्दः षष्ठी विभक्तिः एकवचनं, निरीक्षणम् अकारान्तः नपुंसकलिङ्ग निरीक्षणशब्दः द्वितीया विभक्तिः एकवचनं, कुरुत डुक्कनीयकरणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं, मध्यमपुरुषः बहुवचनं। निश्चय से सृष्टि का निरीक्षण करो। पुस्तकेष्वेव मासक्ताः भवत इति।
पुस्तकेषु अकारान्तः नपुंसकलिङ्ग पुस्तकशब्दः सप्तमी विभक्तिः बहुवचनम् एव अव्ययः म अव्ययः आसक्ताः अकारान्तः पुल्लिङ्गः आसक्तशब्दः प्रथमा विभक्तिः बहुवचनं भवत भूसत्तायां धातुः लोट्लकार मध्यमपुरुषः बहुवचनम् इति अव्ययः। पुस्तकों में ही आसक्त मत हो, ऐसा। पिता अहो पंडिताः चतुराः च युष्माकम् आचार्याः अहो अव्ययः पंडिताः अकारान्तः पुल्लिङ्गः पंडितशब्दः प्रथमा विभक्तिः बहुवचनं चतुराः अकारान्तः पुल्लिङ्गः चतुरशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः युष्माकं सर्वनाम युष्मशब्दः षष्ठी विभक्तिः बहुवचनम् आचार्याः अकारान्तः पुल्लिङ्गः आचार्यशब्दः प्रथमा विभक्तिः बहुवचनम्। पंडिताः चतुराः विशेषणे आचार्याः विशेष्यः। ओहो तुम्हारे आचार्य पंडित और चतुर हैं। सर्वथा पूज्याः भवन्ति ते सर्वथा अव्ययः पूज्याः अकारान्तः पुल्लिङ्गः पूज्यशब्दः प्रथमा विभक्तिः बहुवचनं भवन्ति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः बहुवचनं ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनम्। वे सब प्रकार से पूजनीय होते हैं। अस्तु होवे अधुना गृहं गच्छावः अधुना अव्ययः गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनं गच्छावः गम्लृ गतौ धातुः लट् लकार उत्तमपुरुषः द्विवचनम्। अब घर जाते हैं। भोजनस्य वेला संज्ञाता भोजनस्य अकारान्तः नपुंसकलिङ्ग भोजनशब्दः षष्ठी विभक्तिः एकवचनं वेला आकारान्तः स्त्रीलिङ्गः वेला शब्दः प्रथमा विभक्तिः एकवचनं संज्ञाता आकारान्तः स्त्रीलिङ्गः संज्ञाता शब्दः प्रथमा विभक्तिः एकवचनम्। भोजन का समय हुआ। कश्चिद्बटुर्दर्भ पवित्रपाणिर्वने सदा सिञ्चति बालचूतान् आम्राश्च सिक्ताः पितरश्च तृप्ताः एका क्रिया द्व्यर्थकरी प्रसिद्धा। कश्चित् अव्ययः बटुः उकारान्तः पुल्लिङ्गः बटुशब्दः प्रथमा विभक्तिः एकवचनं दर्भपवित्रपाणिः इकारान्तः पुल्लिङ्गः दर्भपवित्रपाणिशब्दः प्रथमा विभक्तिः एकवचनं वने अकारान्तः नपुंसकलिङ्ग वनशब्दः सप्तमे विभक्तिः एकवचनं सदा अव्ययः सिञ्चति शिचक् शरणे धातुः लट् लकार प्रथमपुरुषः एकवचनं बालचूतान् अकारान्तः पुल्लिङ्गः बालचूतशब्दः द्वितीया विभक्तिः बहुवचनं आम्राः अकारान्तः पुल्लिङ्गः आम्रशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः सिक्ताः अकारान्तः पुल्लिङ्गः सिक्तशब्दः प्रथमा विभक्तिः बहुवचनं पितरः ऋकारान्तः पुल्लिङ्गः पितरः पितृशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः तृप्ताः अकारान्तः पुल्लिङ्गः तृप्तशब्दः प्रथमा विभक्तिः बहुवचनं एका सर्वनाम स्त्रीलिङ्ग एकशब्दः प्रथमा विभक्तिः एकवचनं क्रिया आकारान्तः स्त्रीलिङ्गः क्रियाशब्दः प्रथमा विभक्तिः एकवचनं द्व्यर्थकरी ईकारान्तः स्त्रीलिङ्गः द्व्यर्थकरी शब्दः प्रथमा विभक्तिः एकवचनं प्रसिद्धा आकारान्तः स्त्रीलिङ्गः प्रसिद्धा शब्दः प्रथमा विभक्तिः एकवचनं। दर्भपवित्रपाणिः विशेषणं बटुः विशेष्यः। सिक्ताः विशेषणम् आम्राः विशेष्यः तृप्ताः विशेषणं पितरः विशेष्यः। एका द्व्यर्थकरी प्रसिद्धा विशेषणानि क्रिया विशेष्यः। दर्भेन पवित्रः पाणिः यस्य सः दर्भपवित्रपाणिः। बालः चूतः बालचूतः तान् बालचूतान्। द्वौ अर्थौ द्व्यर्थौ द्व्यर्थौ करोति इति द्व्यर्थकरी। कोई दर्भ पवित्र पाणी ब्रह्मचारी वन में सदा आम के पौधों को सींचता है। आम के पौधे भी सींच गए और पितर भी तृप्त हो गए। एक क्रिया दो प्रयोजनों को सिद्ध करने वाली होती है, ऐसा प्रसिद्ध है।
उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीर्दैवेन देयमिति का पुरुषा वदन्ति। दैवं निहत्य कुरु पौरुषमात्मशक्त्या, यत्ने कृते यदि न सिद्ध्यति कोत्र दोषः। उद्योगिनं नकारान्तः पुल्लिङ्गः उद्योगिन् शब्दः द्वितीया विभक्तिः एकवचनं। पुरुषसिंहम् अकारान्तः पुल्लिङ्गः पुरुषसिंह शब्दः द्वितीया विभक्तिः एकवचनम्। उपैति उपपूर्वक इणगतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। लक्ष्मीः ईकारान्तः स्त्रीलिङ्गः लक्ष्मी शब्दः प्रथमा विभक्तिः एकवचनं। दैवेन अकारान्तः नपुंसकलिङ्ग दैव शब्दः तृतीया विभक्तिः एकवचनं। देयम् अकारान्तः नपुंसकलिङ्ग देय शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। कापुरुषाः अकारान्तः पुल्लिङ्गः कापुरुष शब्दः प्रथमा विभक्तिः बहुवचनं। वदन्ति वदव्यक्तायां वाचि धातुः लट्लकार प्रथमपुरुषः बहुवचनं। दैवम् अकारान्तः नपुंसकलिङ्ग दैव शब्दः द्वितीया विभक्तिः एकवचनं। विहाय अव्ययः। कुरु डुक्रियकरणे धातुः लोट्लकार मध्यमपुरुषः एकवचनं। पौरुषम् अकारान्तः नपुंसकलिङ्ग पौरुष शब्दः द्वितीया विभक्तिः एकवचनं। आत्मशक्त्या इकारान्तः स्त्रीलिङ्गः आत्मशक्ति शब्दः तृतीया विभक्तिः एकवचनं। यत्ने अकारान्तः पुल्लिङ्गः यत्न शब्दः सप्तमी विभक्तिः एकवचनं। कृते अकारान्तः पुल्लिङ्गः कृत शब्दः सप्तमी विभक्तिः एकवचनं। यदि अव्ययः न अव्ययः सिद्ध्यति। सिधु संराद्धौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं। अत्र अव्ययः। दोषः अकारान्तः पुल्लिङ्गः दोष शब्दः प्रथमा विभक्तिः एकवचनम्। उद्योगिनं विशेषणं पुरुषसिंहं विशेष्यः। पुरुषेषु सिंहः पुरुषसिंहः तं पुरुषसिंहम्। कुत्सितः पुरुषः कापुरुषः ते कापुरुषाः। पुरुषस्य भावः पौरुषं तत् पौरुषम्। आत्मनः शक्तिः आत्मशक्तिः तया आत्मशक्त्या। धन परिश्रम करने वाले पुरुष सिंह के पास आती है। भाग्य देने वाला है ऐसा तो कायर पुरुष कहते हैं। भाग्य को छोड़कर अपनी शक्ति से पुरुषार्थ करो। यत्न करने पर भी यदि कार्य सिद्ध नहीं होता है तो यहाँ क्या दोष, अर्थात कोई दोष नहीं। क्षणशः कनशश्चैव विद्यामर्थं च साधयेत्। क्षणे नष्टे कुतो विद्या कणे नष्टे कुतो धनम्। क्षणशः अव्ययः कणशः अव्ययः च अव्ययः एव अव्ययः। विद्याम् आकारान्तः स्त्रीलिङ्गः विद्या शब्दः द्वितीया विभक्तिः एकवचनम्। अर्थम् अकारान्तः पुल्लिङ्गः अर्थशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः साधयेत् साधसंसिद्धौ धातुः विधिलिङ्गलकार प्रथमपुरुषः एकवचनं। क्षणे अकारान्तः पुल्लिङ्गः क्षणशब्दः सप्तमी विभक्तिः एकवचनं। नष्टे अकारान्तः पुल्लिङ्गः नष्टशब्दः सप्तमी विभक्तिः एकवचनं। कुतः अव्ययः विद्या आकारान्तः स्त्रीलिङ्गः विद्याशब्दः प्रथमा विभक्तिः एकवचनं। कणे अकारान्तः पुल्लिङ्गः कणशब्दः सप्तमी विभक्तिः एकवचनं। नष्टे अकारान्तः पुल्लिङ्गः नष्टशब्दः सप्तमी विभक्तिः एकवचनं। कुतः अव्ययः धनम् अकारान्तः नपुंसकलिङ्ग धनशब्दः प्रथमा विभक्तिः एकवचनं। क्षण क्षण को बचा करके विद्या को प्राप्त करना चाहिए और कण कण को बचा करके धन को प्राप्त करना चाहिए। क्षण के नष्ट होने पर विद्या कहाँ, कण के नष्ट होने पर धन कहाँ। इति षड्विंशः पाठः।